स्फुरितभृगुमुनिमोहिन्यम्बरीषादिवृत्तेषु अयि तव हि महत्त्वं सर्वशर्वादिजैत्रं स्थितमिह परमात्मन् निष्कलार्वागभिन्नं किमपि यदवभातं तद्धिरूपं तवैव मूर्तित्रयेश्वर सदाशिवपञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकारश्रेष्ठादिगञ्च तव शङ्करनाम्नि मूर्तौ तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदभिस्त्वदस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्टमेव स हि नाम सहस्रकादि व्याख्यद्भवस्तुतिपरश्च गतिं गतोऽन्ते मूर्तित्रयादिगमुवाच च मन्त्रशास्त्रस्यादौ कलायशु शमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलुक्त्वा त्वामेव तत्र सकलं निजगादनान्यं समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः यद्ब्रह्मकल्पमिह भागवदद्वितीयस्कन्धोदितं वपुरणावृतमीशधात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव ददीयभक्त्या व्यासो हि तेन कृतवान् अधिकारिहेतोः स्कान्दादिकेषु तव हानिवचोत्तवादैः भूधार्थकीर्तिरनुवादविरुद्धवादौ त्रेधात्रवादगदयः खलु रोचनार्ताः स्कान्तादिकेषु भगवोऽत्र विरुद्धवादाः त्वत्तामसद्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषाभिविभो मयोक्तं तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यासोक्तिसारमयभागवतोपगीतक्लेशान् विधूय कुरु भक्तिपरं परात्मन् क्लेशान् विधूय कुरु भक्तिभरं परात्मन् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।